ते रुद्रमण्यैव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां कृते नमः या तैषुशिवतमाशिवं बभोवते धनुः शिवाशरव्यायातपर्यानो रुद्रमृडया या ते रुद्रशिवातनूरघोरा पापकाशिनी प्रयाणस्तनुवाशिन्तमया गिरिशन्ताभिजागशीः या मिषङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्गुर्माहिगुंसीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छावदामुषि यथा नः सर्वमिज्जगदयक्ष्मुखम् सुमना असतो अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषतो अहेगुश्च सर्वाङ्गम्भयन् सर्वाश्चयातु धान्यः असौ यस्ताम्रो अरुणबुधबुभ्रश्चमङ्गलः ये चेमागुं रुद्राभितो ऋक्षिश्रताः सहस्रशो वैशाखुं हेड इमहे असौ योगसर्पतनेलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वान्महं तेभ्यो कर्णमः प्रवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमस्तः मानाय निव्याधिन आव्याधिनीनां पतये नमो नमः कुकुभाभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो प्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च कनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रातरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्प्याय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च ॐ नमः हिरण्याय च प्रपथ्याय च नमः किहुंशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः सृष्ट्याय च हरित्याय च नमो लोप्याय च वलप्याय च नमो उर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशव्याय च नमो पगुरामाणाय च अभिघ्रटे च नमः आख्यरते च प्रख्यरते च नमो वह्किरीटेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्वत्येभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्येभ्यः द्राते अंधसस्पते दरिद्रन्निर्लोहिता येषां पुरुषाणामेषां पशूनाम् आभेर्मारो मो येषां किञ्चनामवत् यातेर्द्रशिवातनुः शिवाश्वाः भेषजी शिवार्द्रस्य भेषजी तया नो नृतजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयत्वीराय प्रपरामहे मतिं यथा नश्यमसद्वपदे ॐ सप्तास्यासन्परिधयस्त्रिसप्तसमिधकृताः देवाय यज्ञन्तं वानाबध्नन् पुरुषं पशुं ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं त्वमघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ श्रीं ह्रीं क्लीं श्रीं श्रिये जातश्रियाय श्रियं वयो अजरिद्रभ्यो अदधाति श्रियं वसा अनामृतत्वमा ऐं भवन्त्यसत्यासामिधां द्रौ श्रेयवैनं तच्छ्रियमां दधाति सन्ततमृचावशुत्कृत्यं सन्धत्ये सन्धीयते प्रदया पशुभिरे एवं वेदा सन्ततश्रेयस्तु समस्तसन्मङ्गलानि भवन्तु नित्यश्रेयस्तु नित्यमङ्गलानि भवन्तु साङ्गसपरिवारसमेत श्रीलक्ष्मी गणपतिस्वामिने नमः आनन्दकर्पूरनिराञ्जनं दर्शयामि निराञ्जनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि बोलो गणेश महाराज की जय।